ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणस्पत आनशृण्वन्नोतिर्विसीदसादनं प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्रयवतु गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ओम्। सर्वेभ्यो नमो नमः। मम नाम महती, एषा मम माता। आवां महर्षि वेदव्यास प्रणीतं श्रीमद्देवी भागवत महापुराणस्य मूलमात्रस्य एकं लघु उपन्यासं कुर्वः। त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देवदेव। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे सृष्ट्वारखिलं जगदिदं सदसत्स्वरूपं शक्त्या स्वया त्रिगुणया परिपाति विश्वं संहृत्य कल्पसमये रमते तथैका तां सर्वविश्वजननीं मनसा स्मरामि। लोके सर्वजीवानां कृते मातृभावस्य महन्महिमा वर्तते। जनः स्वसार्वाधिकश्रद्धां स्वभावतः मातृचरणयोरेव समर्पयति। यतो हि खलु मातुरङ्के सर्वप्रथमं लोकदर्शन सौभाग्यं लभते। अतः माता एव सर्वेषां प्राणिनाम् आदिगुरुरूपेण प्रतिष्ठिता। तस्याः कारुण्यम् अनुग्रहश्च बालिकानाम् ऐहिक परलौकिक कल्याणस्य आधारो अस्ति। एतस्मात् देतेः मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव। श्रुतिवाक्येषु सर्वप्रथमं मातुरेव स्थानं विद्यते। या भगवती महाशक्तिस्वरूपिणी देवी तथा समष्टिस्वरूपिणी सर्वजगन्माता अस्ति। सैव निखिललोकानां कल्याणपथप्रदर्शिका ज्ञानगुरुभूता वर्तते। वस्तुतः महाशक्तिरेव परब्रह्मरूपेण प्रतिष्ठिता अस्ति, या विभिन्नरूपेषु नानाविधाः लीलाः विदधाति। तस्या एव शक्त्या ब्रह्मा विश्वं सृजति, विष्णुः पालयति, शिवः संहरते च। अतः इयमेव जगतः सृष्टिपालनसंहारकारिणी आद्या नारायणी शक्तिरस्ति। एषैव महाशक्ति नवदुर्गा। प्रथमं शैलपुत्री च, द्वितीयं ब्रह्मचारिणी, तृतीयं चन्द्रकण्ठेति कूष्माण्डेति चतुर्थकं, पंचमं स्कन्दमातेति, षष्ठं कात्यायनीति च, सप्तमं कालरात्रीति, महागौरीति चाष्टमं, नवमं सिद्धिदात्री च। नवदुर्गाः प्रकीर्तिताः। इयमेव अन्नपूर्णा। अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्ध्यर्थं भिक्षां देहि च पार्वती। कात्यायनी ललिताम्बा चास्ति। करुणां करुणातरङ्गिताक्षी धृतपाशाङ्कुश पुष्पबाणचापा अणिमादिभिरावृतां मयूखैरहमित्येव विभावये भवानी। गायत्री। ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं
भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। भुवनेश्वरी काली तारा बगला षोडशी त्रिपुरा धूमावती मातंगी कमला पद्मावती दुर्गादयः देव्यः अस्या एव भगवत्याः रूपाणि सन्ति। इयमेव शक्तिमती शक्तिश्च नरश्च नारी च इयमेव मातृधातृ पितामहादिस्वरूपेण अधितिष्ठिता विद्यते। तात्पर्यमिदं यत् परमात्मरूपा महाशक्तिरेव विविधशक्तिरूपेण सर्वत्र क्रीडां कुरुते। शक्तिक्रीडा जगत्सर्वं, शक्तिराहित्यमेव शून्यता। शक्तिरहितो जनः कुत्रापि समाद्रियते। शक्तिरहितो जनः न कुत्रापि समाद्रियते। ध्रुवप्रह्लादौ भक्तिशक्तिकारणेदेव सम्पूजितौ विद्यते। गोपाङ्गनाः प्रेमशक्तित्वादेव जगत्पूज्याः बभूवः। हनुमतः भीष्मश्च ब्रह्मचर्यशक्तिः, वाल्मीकिव्यासयोः कविशक्तिः, भीमार्जुनयोः शौर्यशक्तिः, हरिश्चन्द्रयुधिष्ठिरयोः सत्यशक्तिः, शिवाजी राणाप्रतापयोः वीरशक्तिश्चैव एतेभ्यो महात्मभ्यः श्रद्धां समादरं चार्पयितुं सर्वजनान् प्रेरयति। सर्वत्र शक्तिरेव प्राधान्यम्। अतः प्रकारान्तरेण अभिधातुं शक्यते यत् सम्पूर्णं विश्वं महाशक्तिरेव विलासः। देवी भागवते स्वयं भगवती उद्घोषयति, सर्वं खल्विदमेवाहं नान्यदस्ति सनातनम्। अर्थात् अहमेव समस्तं विश्वमस्मि, मदतिरिक्तम् अन्यत् किमपि सनातनं तत्त्वं न विद्यते। ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छति। दुर्गे स्मृता हरसि भीतिमशेषजन्तोः, स्वस्तैः स्मृता मतिमतीव शुभां ददासि। दारिद्र्यदुःखभयहारिणिका त्वदन्या, सर्वोपकारकरणायष्टार्द्रचित्ता। सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके, शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते। शरणागतदीनार्तपरित्राणपरायणे सर्वस्यार्तिहरे देवि नारायणि नमोऽस्तुते। सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते, भयेभ्यस्त्राहि नो देवि दुर्गे देवि नमोऽस्तुते। रोगानशेषानपहंसि तुष्टान् हृष्टात् कामान् सकलान् भीष्टान्, त्वामाश्रितानां न विपन्नराणां त्वामाश्रिताय श्रेयदां प्रयान्ति। सर्वबाधाप्रशमनं त्रैलोक्यस्याखिलेश्वरी, एवमेव त्वया कार्यम् अस्मद्वैरिविनाशनम्। ॐ लोकाः समस्ता सुखिनो भवन्तु।